गणेशाय नमः। अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य उदकौशिक ऋषिः श्री सीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमद्हनुमानकीलकं श्रीरामचन्द्रप्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। ध्यायेताजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासुवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलविलल्लोचनं नीरदाभं नानालङ्कारदीप्तं तदतमुरुजटामण्डनं रामचन्द्रम् इति ध्यानं। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटाम्बुटमण्डितं सासीतूर्णधनुर्बाणपाणिमतं चरान्तकं स्वलीलया जगत्रातो माविर्भूतं वचं विभुं रामरक्षां पठेत्राज्ञा पापग्निं सर्वकामदां शिरोमे राघवपातु बालं दशरथात्मजः कौसल्येयो दुषोपातु विश्वामित्रपर्यश्रुति ग्रहणं पातु मखत्रादां खं सौमित्रिवत्सलः जिह्वां विद्यानि दिक्पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुध पातु भुजो भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं चामदग्निजि मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशाकटिः पातु सखिनी हनुमत्प्रभुः ऊरूरघुतमः पातु रक्षाकूलविनाशकृत् चानुनी सेतुरुत्पातु जङ्घेदशमुखान्तकः पातु विभीषणशिरः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षाम्यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयिनी भवेत् पातालभूतलव्योमचारिणश्चरचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो नलिप्यते पापे मुक्तिं च विन्दति जगच्चित्रैकमन्त्रेण रामनाम्नापि रक्षितं यः कण्ठे धारयेतस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामीदं युरामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा सुग्नी रामरक्षामि मां तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणां गिरामः सकलापदाम् अभिरामस्त्रीलोकानां रामासीमान् स प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ क्षीरकृष्णाजिनाम्बरौ फलमिमूलाशिनोदान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां शिष्टौ सर्वधनुष्मतां रक्षकूदनिहन्तारौ त्रायेतां नो रघुत्तमौ आत्तसज्जधनुषा विशुकृषा वक्ष्याशुभनिषङ्गसंगिनौ रक्षणाय मम रामलक्ष्मणावग्रतः पथि सदैव गच्छतां सन्नद्धकवचीखड्गीचापबाणादरो इव गच्छन् मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामो दाशरथीशूरो लक्ष्मणाञ्चरोगति काकुत्स्थः पुरुषापूर्णः कौसल्येयो रघुत्तमः वेदान्तविद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् प्रमेयः पराक्रमः इत्येतानि जपे नित्यमद्भक्ताः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादनश्यामं पद्माक्षं पीतवाससं सुवन्ति नामभिर्दिव्ये नते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणानि रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वमे रामचन्द्रो दयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजः पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं वर्षनं भवबीजानाम् अजनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणि सदा विजयते रामं रमेशं भजे रामेणां ह्यदानिशाचरजमो रामाय तस्मै नमः रामानासि परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलय सदा भवतु मे भूराम मामोधर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामावरानने इति श्रीबुधकौशिकविरचितं श्रीरामरक्षासूत्रं सम्पूर्णं शुभं भवतु। ध्यायेताजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासुवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलविलल्लोचनं नीरदाभं नानालङ्कारदीप्तं तदतमुरुजटामण्डनं रामचन्द्रम् इति ध्यानं। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटाम्बुटमण्डितं सासीतूर्णधनुर्बाणपाणिमतं चरान्तकं स्वलीलया जगत्रातो माविर्भूतं वचं विभुं रामरक्षां पठेत्राज्ञा पापग्निं सर्वकामदां शिरोमे राघवः पातु बालं दशरथात्मजः कौसल्येयो दुषोपातु विश्वामित्रपर्यश्रुति ग्रहणं पातु मखत्रादां खं सौमित्रिवत्सलः जिह्वां विद्यानि दिक्पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुध पातु भुजो भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं चामदग्निजि मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशाकटिः पातु सखिनी हनुमत्प्रभुः ऊरूरघुतमः पातु रक्षाकूलविनाशकृत् चानुनी सेतुरुत्पातु जङ्घेदशमुखान्तकः पातु विभीषणशिरः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षाम्यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयिनी भवेत् पातालभूतलव्योमचारिणश्चरचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो नलिप्यते पापे मुक्तिं च विन्दति जगच्चित्रैकमन्त्रेण रामनाम्नापि रक्षितं यः कण्ठे धारयेतस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामीदं युरामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा सुग्नी रामरक्षामि मां तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणां गिरामः सकलापदाम् अभिरामस्त्रीलोकानां रामासीमान् स प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ क्षीरकृष्णाजिनाम्बरौ फलमिमूलाशिनोदान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां शिष्टौ सर्वधनुष्मतां रक्षकूदनिहन्तारौ त्रायेतां नो रघुत्तमौ आत्तसज्जधनुषा विशुकृषा वक्ष्याशुभनिषङ्गसंगिनौ रक्षणाय मम रामलक्ष्मणावग्रतः पथि सदैव गच्छतां सन्नद्धकवचीखड्गीचापबाणादरो इव गच्छन् मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामो दाशरथीशूरो लक्ष्मणाञ्चरोगति काकुत्स्थः पुरुषापूर्णः कौसल्येयो रघुत्तमः वेदान्तविद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् प्रमेयः पराक्रमः इत्येतानि जपे नित्यमद्भक्ताः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादनश्यामं पद्माक्षं पीतवाससं सुवन्ति नामभिर्दिव्ये नते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणानि रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम
शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतेर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं वर्षनं भवबीजानाम् अजनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणां ह्यदा निशाचरजमो रामाय तस्मै नमः रामानासि परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलय सदा भवतु मे भूराम मामोद्धर राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नामावरानने इति श्रीबुधकौशिकविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णं शुभं भवतु ध्यायेताजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासुपसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलविलल्लोचनं नीरदाभं नानालङ्कारदितं तदतमृषटामण्डनं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासीतूर्णधनुर्बाणपाणिमत्तं चरान्तकं स्वलीलया जगत्रातुम् आविर्भूतं वचं विभुं रामरक्षां पठेत्राध्या पापग्निं सर्वकामदां चिरो मे राघवः पातु बालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रपर्यश्रुति ग्रहणं पातु मखत्रादां खं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं चामदग्निचित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशाकटिः पातु सखिनी हनुमत्प्रभुः ऊरू रघुत्तमः पातु रक्षाकुलविनाशकृत् चानुनी सेतुकृत्पातु जङ्घेदशमुखान्तकः पातु विभीषणशिरः पातु रामो अखिलं वपुः एतां रामबलोपेतां रक्षाम्यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयिनी भवेत् पातालभूतलव्योमचारिणश्चर्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापे बुद्धिमुक्तिं च विन्दति जगच्चेत्रैकमन्त्रेण रामनाम्नापि रक्षितं यः कण्ठे धारयेतस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामीदं युरामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा सुज्ञी रामरक्षामि मामरः तथा लिखितमन्त्राधा प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रीलोकानां रामः श्रीमान् प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ क्षीरकृष्णाजिनाम्बरौ फलमिन्मूलाशिनोदान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां शिष्टौ सर्वधनुष्मदां रक्षकूदनिहन्तारो त्रायितां नो रघुत्तमौ आत्तसज्जधनुषा विशुकृशावक्ष्याशुभनिषङ्गसंगिनौ रक्षणाय मम रामलक्ष्मणावगतः पथि सदैव गच्छतां सन्नद्धकवचीकड्गीचापबाणादरो इव गच्छन् मनोरथोऽस्माकं रामः पातु सरक्ष्मणः रामो दाशरथीशूरो लक्ष्मणाञ्चरोगति काकुत्स्थः पुरुषापूर्णः कुसलेयो रघुत्तमः वेदान्तवेद्यो यतीशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् प्रमेयः पराक्रमः इत्येतानि च नित्यमद्भुताः श्रुतयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादरश्यामं पद्माक्षं पीतवाससं सुवन्ति नामभिर्दिव्ये नते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणानि रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतेर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं वर्षनं भवबीजानाम् अजनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणां ह्यदा निशाचरजमो रामाय तस्मै नमः रामानासि परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलय सदा भवतु मे भूराम मामोद्धर राम रामेति रमे मनोरमे सहस्रनाम तत्तुल्यं राम नामावरानने इति श्रीबुधकौशिकविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णं शुभं भवतु ध्यायेताजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासुपसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलविलल्लोचनं नीरदाभं नानालङ्कारदिक्तं तदतमृषटामण्डनं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासीतूर्णधनुर्बाणपाणिमत्तं चरान्तकं स्वलीलया जगत्रातुम् आविर्भूतं वचं विभुं रामरक्षां पठेत्राध्या पापग्निं सर्वकामदां शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रपर्यश्रुति ग्रहणं पातु मखत्रादां खं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं चामदग्निचित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशाकटिः पातु सखिनी हनुमत्प्रभुः ऊरू रघुत्तमः पातु रक्षाकुलविनाशकृत् चानुनी सेतुकृत्पातु जङ्घेदशमुखान्तकः पातु विभीषणशिरः पातु रामो अखिलं वपुः एतां रामबलोपेतां रक्षाम्यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयिनी भवेत् पातालभूतलव्योमचारिणश्चर्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापे बुद्धिमुक्तिं च विन्दति जगच्चेत्रैकमन्त्रेण रामनाम्नापि रक्षितं यः कण्ठे धारयेतस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामीदं युरामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते
जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षामि मामरः तथा लिखितमन्त्रातः प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणां विरामसकलापदाम् अभिरामश्रीलोकानां रामासीमांसन प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ क्षीरकृष्णाजिनाम्बरौ फलमीमूलाश्रिनोदान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकूदनिहन्तारो त्रायितां नो रघुत्तमौ आतसज्जधनुषा विशुकृशावक्ष्या शुभनिशङ्गसंगिनौ रक्षणाय मम रामलक्ष्मणावगतः पथि सदैव गच्छतां सन्नद्धकवचीकटी चापबाणादरो इव गच्छन् मनोरथोऽस्माकं रामपातु सुलक्ष्मणः रामो दाशरथीशूरो लक्ष्मणानुचरोपरि काकुत्स्थः पुरुषापूर्णः कौसल्ययो रघुत्तमः वेदान्तवेद्यो यतीशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् पराक्रमः इत्येतानि च नित्यमद्भुताः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादरश्यामं पद्माक्षं पीतवाससं सुमन्ति नाम भिर्दिव्ये नते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणानि रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गुणामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालु नान्यं चानि नैव चानि न चानि दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतेर्यस्य तं वन्दे रघुनन्दनं युगाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूशन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं वर्षनं भवबीजानाम् अजनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणां यथानिशाचरजमो रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलये सदा भवतु मे भूराम मामोद्धर राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नामावरानने इति श्रीबुद्धकौशिकविरचितं श्रीरामरक्षासूत्रं सम्पूर्णं शुभं भवतु ध्यायेताजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासुपसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाकारूढसीतामुखकमलविलल्लोचनं नीरदाभं नानालङ्कारदितं तदतमुरुजटामण्डनं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासीतूर्णधनुर्बाणपाणिनतं चरान्तकं स्वलीलया जगत्रातु आविर्भूतं वचं विभुं रामरक्षां पठेत्राध्यापापगृहीं सर्वकामदां शिरो मे राघव पातु भालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रपर्यश्रुति ग्रहणं पातु मखत्रादां सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजो भगदेशकारुकः करौ सीतापतिः पातु हृदयं चामदग्निजि मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशाकटिः पातु सखिनी हनुमत्प्रभुः ऊरू रघुत्तमः पातु रक्षकूलविनाशकृ चानुनी सेतुकृत् पातु जङ्घेदशमुखान्तकः पातु विभीषणशिरः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षाम्याः सुकृतिं पठेत् सचिरायुः सुखी पुत्री विजयिनी भवेत् पातालभूतलव्योमचारिणश्चर्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापे भुक्तिमुक्तिं च विन्दति जगच्चेतेकमन्त्रेण रामनाम्नापि रक्षितं यः कण्ठे धारयेतस्य परस्ताः सर्वसिद्धयः वज्रपञ्जरनामेदं युरामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षामि मामरः तथा लिखितमन्त्रातः प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणां विरामसकलापदाम् अभिरामश्रीलोकानां रामासीमांसन प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ क्षीरकृष्णाजिनाम्बरौ फलमीमूलाश्रिनोदान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकूदनिहन्तारो त्रायितां नो रघुत्तमौ आतसज्जधनुषा विशुकृशावक्ष्या शुभनिशङ्गसंगिनौ रक्षणाय मम रामलक्ष्मणावगतः पथि सदैव गच्छतां सन्नद्धकवचीकटी चापबाणादरो इव गच्छन् मनोरथोऽस्माकं रामपातु सुलक्ष्मणः रामो दाशरथीशूरो लक्ष्मणानुचरोपरि काकुत्स्थः पुरुषापूर्णः कौसल्ययो रघुत्तमः वेदान्तवेद्यो यतीशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् पराक्रमः इत्येतानि च नित्यमद्भुताः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादरश्यामं पद्माक्षं पीतवाससं सुमन्ति नाम भिर्दिव्ये नते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणानि रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गुणामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालु नान्यं चानि नैव चानि न चानि दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतेर्यस्य तं वन्दे रघुनन्दनं युगाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूशन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं वर्षनं भवबीजानाम् अजनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणां यथानिशाचरजमो रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलये सदा भवतु मे भूराम मामोद्धर राम रामेति रमे मनोरमे सहस्रनाम तत्तुल्यं राम नामावरानने इति श्रीबुद्धकौशिकविरचितं श्रीरामरक्षासूत्रं सम्पूर्णं शुभं भवतु
ध्यायेताजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासुवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाकारूढसीतामुखकमलविलल्लोचनं नीरदाभं नानालङ्कारदितं तदतं मृषटामण्डनं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपीतं जटामुकुटमण्डितं सासीतूर्णधनुर्बाणपाणिमतं जरान्तकं स्वलीलया जगत्रादुमाविर्भूतं वचं विभुं रामरक्षां पठेत्राध्यापापगीं सर्वकामदां शिरोमि राघव पातु भालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रपर्यश्रुति ग्रहणं पातु मखत्रादां सौमित्रिवत्सलः जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्दौ दिव्यायुध पातु भुजो भग्नेशकार्मुकः करौ सीतापति पातु हृदयं चामदग्निजि मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशाकटि पातु सखिनी हनुमत्प्रभुः ऊरू रघुत्तमः पातु रक्षकूलविनाशकृ चानुनी सेतु पातु जङ्घेदशमुखान्तकः पातु विभीषणशिरः पातु रामो अखिलं वपुः एतां रामबलोपेतां रक्षाम्याः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयिनी भवेत् पातालभूतलव्योमचारिणश्चरचारिणः न द्रष्टुमपि शतास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापे मुक्तिं च विन्दति जगच्चेत्रैकमन्त्रेण रामनाम्नापि रक्षितं यः कण्ठे धारयेतस्य प्रस्था सर्वसिद्धयः वज्रपञ्जरनामीदं युरामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टान् यथा सुग्नी रामरक्षामि मामरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणां वीरामः सकलापदाम् अभिरामश्रीलोकानां रामासीमांसः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ क्षीरकृष्णाजिनाम्बरौ फलमिन्मूलाशिनोदान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसपानां श्रेष्ठौ सर्वधनुष्मतां रक्षकूलनिहन्तारौ त्रायितां नो रघुत्तमौ आत्तसज्जधनुषा विशुकृषा वक्षिया रक्षणाय मम रामलक्ष्मणावगतः पति सदैव गच्छतां सन्नद्धः कवचीकटी चापबाणादरो युवा गच्छन् मनोरथोऽस्माकं रामः पातु सलक्ष्मणः रामो दाशरथीशूरो लक्ष्मणांशरोगति काकुत्स्थः पुरुषापुरुणः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् पराक्रमः इत्येतानि च पेन्नित्यमद्भक्ताः श्रद्धयान्तः अश्वमेधादिकं पुण्यं सम्प्राप्नुतेन संशयः रामं दुर्वादरश्यामं पद्माक्षं पीतवाससं सुमन्ति नाम भिर्दिव्ये नते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणाय रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं युगाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं वर्षनं भवबीजानाम् अजनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणां यथानिशाचरचमू रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलय सदा भवतु मे भूराम मामोत्तर राम रामेति रमे रामे मनोरमे सहस्रनाम ततुल्यं राम नामावरानने इति श्रीबुधकौशिकविरचितं श्रीरामरक्षासूत्रं सम्पूर्णं शुभं भवतु ध्यायेताजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासुवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाकारूढसीतामुखकमलविलल्लोचनं नीरदाभं नानालङ्कारदित्तं तदतं मृषटामण्डनं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपीतं जटामुकुटमण्डितं सासीतूर्णधनुर्बाणपाणिमत्तं जरान्तकं स्वलीलया जगत्रातुमाविर्भूतं वचं विभुं रामरक्षां पठेत्राध्यापापगीं सर्वकामदां शिरोमि राघव पातु भालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रपर्यश्रुति ग्रहणं पातु मखत्रादां सौमित्रिवत्सलः जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्दौ दिव्यायुध पातु भुजो भग्नेशकार्मुकः करौ सीतापति पातु हृदयं चामदग्निजि मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशाकटि पातु सखिनी हनुमत्प्रभुः ऊरू रघुत्तमः पातु रक्षकूलविनाशकृ चानुनी सेतु पातु जङ्घेदशमुखान्तकः पातु विभीषणशिरः पातु रामो अखिलं वपुः एतां रामबलोपेतां रक्षाम्याः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयिनी भवेत् पातालभूतलव्योमचारिणश्चरचारिणः न द्रष्टुमपि शतास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापे मुक्तिं च विन्दति जगच्चेत्रैकमन्त्रेण रामनाम्नापि रक्षितं यः कण्ठे धारयेतस्य प्रस्था सर्वसिद्धयः वज्रपञ्जरनामीदं युरामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टान् यथा सुग्नी रामरक्षामि मामरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणां वीरामः सकलापदाम् अभिरामश्रीलोकानां रामासीमांसः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ क्षीरकृष्णाजिनाम्बरौ फलमिन्मूलाशिनोदान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसपानां श्रेष्ठौ सर्वधनुष्मतां रक्षकूलनिहन्तारौ त्रायितां नो रघुत्तमौ आत्तसज्जधनुषा विशुकृषा वक्षिया रक्षणाय मम रामलक्ष्मणावगतः पति सदैव गच्छतां सन्नद्धः कवचीकटी चापबाणादरो युवा गच्छन् मनोरथोऽस्माकं रामः पातु सलक्ष्मणः रामो दाशरथीशूरो लक्ष्मणांशरोगति काकुत्स्थः पुरुषापुरुणः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् पराक्रमः इत्येतानि च पेन्नित्यमद्भक्ताः श्रद्धयान्तः अश्वमेधादिकं पुण्यं सम्प्राप्नुतेन संशयः रामं दुर्वादरश्यामं पद्माक्षं पीतवाससं सुमन्ति नाम भिर्दिव्ये नते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणाय रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम
शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृणामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं युगाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं वर्षनं भवबीजानाम् अजनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विषयते रामं रमेशं भजे रामेणां यदा निशाचरचमू रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलय सदा भवतु मे भूराम मामोधर राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नामावरानने इति श्रीबुधकौशिकविरचितं श्रीरामरक्षासूत्रं सम्पूर्णं शुभं भवतु। ध्यायेताजान्बाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासुवसानं नवकमलदलसर्पिनेत्रं प्रसन्नं वामाकारूढसीतामुखकमलविलल्लोचनं नीरदाभं नानालङ्कारदिक्तं तदतं मृषटामण्डनं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासीतूर्णधनुर्बाणं पाणिमत्तं चरान्तकं स्वलीलया जगत्रातुमाविर्भूतं वचं विभुं रामरक्षां पठेत्राध्या पापग्निं सर्वकामदां शिरो मे राघव पातु भालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रपर्यश्रुति ग्रहणं पातु मखत्रादां सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं चामदग्निजि मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशाकटिः पातु सखिनी हनुमत्प्रभुः ऊरू रघुत्तमः पातु रक्षकूलविनाशकृत् चानुनी सेतुकृत् पातु जङ्घेदशमुखान्तकः पातु विभीषणशिरः पातु रामो अखिलं वपुः एतां रामबलोपेतां रक्षाम्याः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयिनी भवेत् फातालभूतलव्योमचारिणश्चरचारिणः न द्रष्टुमपि शतास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो नलिप्यते पापे मुक्तिं च विन्दति जगच्चैत्रैकमन्त्रेण रामनाम्नाभि रक्षितं यः कण्ठे धारयेतस्य परस्ताः सर्वसिद्धयः वज्रपञ्जरनामीदं युरामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा सुज्ञे रामरक्षामि मां नरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणां विरामः सकलापदां अभिरामश्रीलोकानां रामासीमांसनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ क्षीरकृष्णाजिनाम्बरौ फलमिन्मूलाशिनोदान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसपानां श्रेष्ठौ सर्वधनुष्मतां रक्षकूलनिहन्तारौ त्रायितां नो रघुत्तमौ आत्तसज्जधनुषा विशुकृशावक्ष्याशुभनिशङ्गसंगिनौ रक्षणाय मम रामलक्ष्मणावग्रतः पथि सदैव गच्छतां सन्नद्धकवचीकटी चापबाणादरो इव गच्छन् मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामो दाशरथीशूरो लक्ष्मणाञ्चरोपदी काकुस्नाकुशाकुरणः कुशल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभाषी मां प्रणीया पराक्रमः इत्येतानि च पेन्नित्यमगताः श्रद्धयान्तः अश्वमेधादिकं पुण्यं सम्प्राप्नुतेन संशयः रामं दुर्वादनश्यामं पद्माक्षं पीतवाससं सुमन्ति नामभिर्दिव्ये नते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणानि रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृणामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं युगाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं वर्षनं भवबीजानाम् अजनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विषयते रामं रमेशं भजे रामेणां यथा निशाचरचमू रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलय सदा भवतु मे भूराम मामोधर राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नामावरानने इति श्रीबुधकौशिकविरचितं श्रीरामरक्षासूत्रं सम्पूर्णं शुभं भवतु। ध्यायेताजान्बाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासुवसानं नवकमलदलसर्पिनेत्रं प्रसन्नं वामाकारूढसीतामुखकमलविलल्लोचनं नीरदाभं नानालङ्कारदिक्तं तदतं मृषटामण्डनं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासीतूर्णधनुर्बाणं पाणिमत्तं चरान्तकं स्वलीलया जगत्रातुमाविर्भूतं वचं विभुं रामरक्षां पठेत्राध्या पापग्निं सर्वकामदां शिरो मे राघव पातु भालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रपर्यश्रुति ग्रहणं पातु मखत्रादां सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं चामदग्निजि मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशाकटिः पातु सखिनी हनुमत्प्रभुः ऊरू रघुत्तमः पातु रक्षकूलविनाशकृत् चानुनी सेतुकृत् पातु जङ्घेदशमुखान्तकः पातु विभीषणशिरः पातु रामो अखिलं वपुः एतां रामबलोपेतां रक्षाम्याः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयिनी भवेत् फातालभूतलव्योमचारिणश्चरचारिणः न द्रष्टुमपि शतास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो नलिप्यते पापे मुक्तिं च विन्दति जगच्चैत्रैकमन्त्रेण रामनाम्नाभि रक्षितं यः कण्ठे धारयेतस्य परस्ताः सर्वसिद्धयः वज्रपञ्जरनामीदं युरामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते
लभते जयमङ्गलम् आदिशवान् यथा सुग्नी रामरक्षामि मामरः तथा लिखितवान् प्रातः प्रबुद्धो कौशिकः आरामः कल्पवृक्षाणां वीरामसकलापदाम् अभिरामस्त्रीलोकानां रामः सीमान् सः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ क्षीरकृष्णाजिनाम्बरौ फलमिन्मूलाशिनौदान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकूलनिहन्तारौ त्रायितां नो रघुत्तमौ आत्तसज्जधनुषा विशुकृशावक्ष्याशुभनिशङ्गसंगिनौ रक्षणाय मम रामलक्ष्मणावगतः पथि सदैव गच्छतां सन्नद्धः कवचिखड्गी चापबाणादरो इव गच्छन् मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामो दाशरथीशूरो लक्ष्मणाञ्चरोगति काकुस्ताकुशाकुर्णः कौसल्ययो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभाषी मान्त्रणीया पराक्रमः इत्येतानि च पेन्नित्यमद्भक्ताः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादनश्यामं पद्माक्षं पीतवाससं सुमन्ति नामभिर्दिव्ये नते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रामरायं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं योगाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं वर्षणं भवबीजानां अजनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणां ह्यतानिशाचरचमु रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलये सदा भवतु मे भूराम मामोधर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नामावरानने इति श्रीबुद्धकौशिकविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णं शुभं भवतु ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासुवसानं नवकमलतलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलविलल्लोचनं नीरराघं नानालङ्कारलिप्तं ददतमुरुजटामण्डनं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटाम्पुटमण्डितं सासीतूर्णधनुर्बाणपाणिमत्तं चरान्तकं स्वलीलया जगत्रादो माविर्भूतं वचं विभुं रामरक्षां पठेत्राध्यापापग्निं सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुति ग्रहणं पातु मखत्रादाङ्कं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः सन्धौ दिव्यायुध पातु भुजो भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं चामदग्निजि मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशाकटिः पातु सखिनी हनुमप्रभुः ऊरू रघुत्तमः पातु रक्षकूलविनाशकृ चानुनी सेतुकृत् पातु जङ्घेदशमुखान्तकः पादौ विभीषणशिरः पातु रामो अखिलं वपुः एतां रामबलोपेतां रक्षाम्यः सुकृतिं पठेत् सचिरायुः सुखी पुत्री विजयिनी भवेत् पातालभूतलव्योमचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापे मुक्तिं च विन्दति जगच्चित्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत्तस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामीदं युरामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा सुग्नी रामरक्षामि मामरः तथा लिखितवान् प्रातः प्रबुद्धो कौशिकः आरामः कल्पवृक्षाणां वीरामसकलापदाम् अभिरामस्त्रीलोकानां रामः सीमान् सः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ क्षीरकृष्णाजिनाम्बरौ फलमिन्मूलाशिनौदान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकूलनिहन्तारौ त्रायितां नो रघुत्तमौ आत्तसज्जधनुषा विशुकृशावक्ष्याशुभनिशङ्गसंगिनौ रक्षणाय मम रामलक्ष्मणावगतः पथि सदैव गच्छतां सन्नद्धः कवचिखड्गी चापबाणादरो इव गच्छन् मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामो दाशरथीशूरो लक्ष्मणाञ्चरोगति काकुस्ताकुशाकुर्णः कौसल्ययो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभाषी मान्त्रणीया पराक्रमः इत्येतानि च पेन्नित्यमद्भक्ताः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादनश्यामं पद्माक्षं पीतवाससं सुमन्ति नामभिर्दिव्ये नते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रामरायं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं योगाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं वर्षणं भवबीजानां अजनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणां ह्यतानिशाचरचमु रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलये सदा भवतु मे भूराम मामोधर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नामावरानने इति श्रीबुद्धकौशिकविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णं शुभं भवतु।
ध्यायेदाचां बाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासुवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलविलल्लोचनं नीरराघं नानालङ्कारदीप्तं तदतमुरुजटामण्डनं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं रामकुटमण्डितं सासीतूर्णधनुर्बाणपाणिमतं चरान्तकं स्वलीलया जगत्रादो माविर्भूतं वचं विभुं रामरक्षां पठेत्राध्यापापगीं सर्वकामदां शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रप्रियश्रुति घ्राणं पातु मखत्रादां सौमित्रिवत्सलः जिह्वां विद्यानि दिक्पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुध पातु भुजो भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं चामदग्निजि मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशाकटिः पातु सखिनी हनुमद्प्रभुः ऊरू रघुत्तमः पातु रक्षकूलविनाशकृत् चानुनी सेतुकृत् पातु जङ्घेदशमुखान्तकः पातु विभीषणशिरः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षाम्यः सुकृती पठेत् स चिरायुः सुखी पुत्री विजयिनी भवेत् पातालभूतलव्योमचारिणः शर्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापे भुक्तिमुक्तिं च विन्दति जगच्चेतेकमन्त्रेण रामनाम्नाभिः रक्षितं यः कण्ठे धारयेत्तस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामीदं युरामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा सुग्नी राम रक्षामि मां रः तथा लिखितवान् भ्राता प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणां वीरामः सकलापदां अभिरामस्त्रीलोकानां रामः सीमान् प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ क्षीरकृष्णाजिनाम्बरौ फलमिन्मूलाशिनोदान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकूदनिहन्तारौ त्रायेतां नो रघुत्तमौ आतसज्जधनुषा विशुकृशावक्ष्याशुभनिशङ्गसंगिनौ रक्षणाय मम रामलक्ष्मणावगतः पथि सदैव गच्छतां सन्नद्धकवचीकटिचापबाणादरो इव गच्छन्मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामो दाशरथीशूरो लक्ष्मणाञ्चरोपरि काकुत्स्थापृशाकृणः कौसल्येयो रघुत्तमः वेदान्तविद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् पराक्रमः इत्येतानि च पेन्नित्यमद्भुताः श्रद्धयान्तः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादनश्यामं पद्माक्षं पीतवाससं सुमन्ति नाम भिर्दिव्ये नते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रामरायं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं वर्षणं भवति ईजानाम् अजनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणां ह्यदानिशाचरचमू रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलये सदा भवतु मे भो राम मामोद्धर राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नामावरानने इति श्रीबुधकौशिकविरचितं श्रीरामरक्षासूत्रं सम्पूर्णं शुभं भवतु।